श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवांसहस्तनुः व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा, स्वस्ति न पूषा विश्ववेदा, स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय नमः। शान्ति गणेशाय नमः। ॐ नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादत्मासि नित्यम्। ऋतं वच्चमिति सत्यं वच्चमि। अवत्वं मा अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानूचानं वशिष्यम्, अवपश्चातात्, अवं पुरस्तात्, अवोत्तरातात्, अवदक्षिणात्तात्, अवचोर्ध्वात्तात्, अवाधरात्तात्, सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय, त्वं वाङ्मयचस्त्वं ब्रह्ममय, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि, सर्वजगदिदं त्वत्तो जायते, सर्वजगदिदं त्वत्तस्तिष्ठति, सर्वजगदिदं परिलयमेष्यति, सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणयत्रयातीत, त्वमवस्थात्रयातीत, त्वं देहत्रयातीत, त्वं कालत्रयातीत, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकम्। त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवः सरोम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तदमनुस्वरूपं मनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्रायत्री छन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमेवं जतन्दारं च तम्। वावेन पोतं च षष्ठयातं पतुपे पुरुषार्परम् एवं धायति यो नित्यं स योगी योगिनां गणम्। नमो। गणपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तु जम्बूधाराय फलन्ताय पितङ्गलाशिने शिवसुताय शिवरतमूर्तं नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुः व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय नमः। शान्ति गणेशाय नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादत्मासि नित्यं। ऋतं वच्चमिति सत्यं वच्चमि। अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मय चस्त्वं चिन्मय त्वं वाङ्मय चस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं त्वत्तो जायते सर्वजगदिदं त्वत्तस्तिष्ठति सर्वजगदिदं परिलयमेष्यति सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणयत्रयातीत त्वमवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकम्। त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धम् एतत्तदमनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्राय त्रिछन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससम्। रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमेवं जतन्दारं च तम्। वावेन पोतं च सष्टयातं पतुपे पुरुषार्परं एवं धायति यो नित्यं स योगी योगिनां नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तु जम्बूधाराय पलन्ताय विघ्ननाशिने शिवसुताय शिवरतमुत्तम नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुः व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय शान्ति गणेशाय। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादत्मासि नित्यं। ऋतं वच्चमिति सत्यं वच्चमि। अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय त्वं वाङ्मयचस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं त्वत्तो जायते सर्वजगदिदं त्वत्तस्तिष्ठति सर्वजगदिदं परिलयमेष्यति सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणयत्रयातीत त्वमवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकम्। त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवः सरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तदमनुस्वरूपं मनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपं बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्रायत्री छन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे। प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणम् रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमेवं जतन्दारं च तम्। वावेन पोतं च स्वष्टयातं कुतुपे पुरुषार्परं लेवं धायति यो नित्यं स योगी योगिनां नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तु यम्बुधाराये पलन्ताय विघ्ननाशिने शिवसुताय शिवरतमुत्तम नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुः व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय शान्ति गणेशाय। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादत्मासि नित्यं। ऋतं वच्चमिति सत्यं वच्चमि। अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय त्वं वाङ्मयचस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं त्वत्तो जायते सर्वजगदिदं त्वत्तस्तिष्ठति सर्वजगदिदं परिलयमेष्यति सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणयत्रयातीत त्वमवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकं त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तदमनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपम्। अनुसन्धानम् संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्रायत्री छन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनवेवं जतन्दारं च तम्। वावेन पोतं च षष्ठयातं कतुपे पुरुषार्परं एवं धायति यो नित्यं स योगी योगिनां नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तु यम्बुधाराये बलन्ताय विघ्ननाशिने शिवसुताय शिवरतमुत्तम नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुः व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय नमः। शान्ति गणेशाय नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादत्मासि नित्यं। ऋतं वच्चमिति सत्यं वच्चमि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय त्वं वाङ्मयचस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं त्वत्तो जायते सर्वजगदिदं त्वत्तस्तिष्ठति सर्वजगदिदं परिलयमेष्यति सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणयत्रयातीत त्वमवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकम्। त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवः सरो। अनादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तद मनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्रायत्री छन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमेवं जतन्दारं च तम्। वावेन पोतं च सष्टयातं पतुपे पुरुषार्परम् एवं धायति यो नित्यं स योगी योगिनां गणं। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तु यम्बुधाराये फलन्ताय विघ्ननाशिने शिवसुताय शिवरतमुत्तम नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुः व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय शान्ति गणेशाय। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादत्मासि नित्यं। ऋतं वच्चमिति सत्यं वच्चमि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय त्वं वाङ्मयचस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं त्वत्तो जायते सर्वजगदिदं त्वत्तस्तिष्ठति सर्वजगदिदं त्वयि सर्वजगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणयत्रयातीत त्वमवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं। मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकं। त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तद मनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्रायत्री छन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनवेवं जतन्दारं च तं वावेन पोतं च षष्ठयातं पतुपे पुरुषात्परं एवं धायति यो नित्यं स योगी योगिनां गणं। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तु यम्बुधाराये बलन्ताय विघ्ननाशिने शिवसुताय शिवरतमुक्तं नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुः व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय शान्ति गणेशाय। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादत्मासि नित्यं। ऋतं वच्चमिति सत्यं वच्चमि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय त्वं वाङ्मयचस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं त्वत्तो जायते सर्वजगदिदं त्वत्तस्तिष्ठति सर्वजगदिदं। सर्वजगदिदं परिलयमेष्यति। सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणयत्रयातीत त्वमवस्थात्रयातीत। त्वं देहत्रयातीत त्वं कालत्रयातीत। त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकम्। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवः सरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तद मनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्राय त्रिछन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमेवं जतन्दारं च तं। वावेन पोतं च षष्ठयातं पतुपे पुरुषार्परं एवं धायति यो नित्यं स योगी योगिनां गणं। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तुयं भूधाराये पलन्ताय पितुनलाशिने शिवसुताय शिवरतमुत्तं नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुः व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय शान्ति गणेशाय। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादत्मासि नित्यम्। ऋतं वच्चमिति सत्यं वच्चमि। अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। चस्त्वं चिन्मय त्वं वाङ्मय चस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं त्वत्तो जायते सर्वजगदिदं त्वत्तस्तिष्ठति सर्वजगदिदं परिलयमेष्यति सर्वजगदिदं परिप्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणयत्रयातीत त्वमवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकम् त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तम् इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवः सरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तदमनुस्वरूपं मनुस्वरूपम् गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या गणकर्षि निच्छित्रायत्री छन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमेवं जतन्नारयं च तम्। वावेन पोतं च षष्ठयातं पतुपे पुरुषात्परं एवं धायति यो नित्यं स योगी योगिनां नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेस्तुयं दुधाराये पलन्ताय विघ्ननाशिने शिवसुताय शिवरतमुक्तं नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुपु व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय तव शान्ति गणेशाय तव। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादत्मासि नित्यम्। ऋतं वच्चमिति सत्यं वच्चमि अवत्वं मा अववक्तात्। अववाक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय, त्वं वाङ्मयचस्त्वं ब्रह्ममय, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि, सर्वजगदिदं त्वत्तो जायते, सर्वजगदिदं त्वत्तस्तिष्ठति, सर्वजगदिदं परिलयमेष्यति, सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीत, त्वमवस्थात्रयातीत, त्वं देहत्रयातीत, त्वं कालत्रयातीत, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकम्। त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तद मनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्रायत्री छन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमेवं जतन्दारं च तं। भावेन पोतं च षष्ठयातं कुतुपे पुरुषार्परं एवं धायति यो नित्यं स योगी योगिनां नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तु जम्बूधाराय फलन्ताय विघ्ननाशिने शिवसुताय शिवरतमुत्तं नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुः व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शां गणेशाय तव शान्ति गणेशाय तव। ॐ नमस्ते गणपतये। गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादत्मासि नित्यम्। ऋतं वच्चमिति सत्यं वच्चमि। अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय त्वं वाङ्मयचस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं त्वत्तो जायते सर्वजगदिदं त्वत्तस्तिष्ठति सर्वजगदिदं परिलयमेष्यति सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणयत्रयातीत त्वमवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकम्। त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तम् इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवः सरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तदमनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपम् नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्रायत्री छन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तचतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमेवं जतन्दारं च तम्। वावेन पोतं च षष्टयातं पतुपे पुरुषार्परं एवं धायति यो नित्यं स योगी योगिनां गणं। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तु यम्बुधाराये पलन्ताय पितुङ्गलाशिने शिवसुताय शिवरतमूर्तं नमः। ॐ श्रीगणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुपु व्यशेम देवहितं यदायु। स्वस्ति न इन्द्रो वृद्धश्रवा, स्वस्ति न पूषा विश्ववेदा, स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय नमः। शान्ति। गणेशाय नमः। ॐ नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादत्मासि नित्यम्। ऋतं वच्चमिति सत्यं वच्चमि। अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मय चस्त्वं चिन्मय, त्वं वाङ्मय चस्त्वं ब्रह्ममय, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि, सर्वजगदिदं त्वत्तो जायते, सर्वजगदिदं त्वत्तस्तिष्ठति, सर्वजगदिदं परिलयमेष्यति, सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीत, त्वमवस्थात्रयातीत, त्वं देहत्रयातीत, त्वं कालत्रयातीत, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकम्। त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सर्वम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तदमनुस्वरूपं मनुस्वरूपम् गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्राय त्रिछन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनवेवं जतन्दारं च तम्। वावेन पोतं च षष्ठयातं पतुपे पुरुषार्परं एवं धायति यो नित्यं स योगी योगिनां नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तु जम्बूधाराये फलन्ताय पितङ्गलाशिने शिवसुताय शिवरतमुत्तम नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री कर्णेभिः शृणुयाम देवा। भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुभु व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा, स्वस्ति न पूषा विश्ववेदा, स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय नमः। शान्ति गणेशाय नमः। ॐ नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादत्मासि नित्यं। ऋतं वच्चमिति सत्यं वच्चमि। अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय, त्वं वाङ्मयचस्त्वं ब्रह्ममय, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि, सर्वजगदिदं त्वत्तो जायते, सर्वजगदिदं त्वत्तस्तिष्ठति, सर्वजगदिदं परिलयमेष्यति, सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीत, त्वमवस्थात्रयातीत, त्वं देहत्रयातीत, त्वं कालत्रयातीत, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकम्। त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवः सरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तद मनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्रायत्री छन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमेवं जतन्दारं च तं वावेन पोतं च षष्ठयातं पतुपे पुरुषार्परं एवं धायति यो नित्यं स योगी योगिनां नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तुयं धाराये पलन्ताय पितुनलाशिने शिवसुताय शिवरतमुत्तम। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवांसहस्तनुः व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा, स्वस्ति न पूषा विश्ववेदा, स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय शान्ति गणेशाय। ॐ नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादत्मासि नित्यं। ऋतं वच्चमिति सत्यं वच्चमि। अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय, त्वं वाङ्मयचस्त्वं ब्रह्ममय, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि, सर्वजगदिदं त्वत्तो जायते, सर्वजगदिदं त्वत्तस्तिष्ठति, सर्वजगदिदं परिलयमेष्यति, सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीत, त्वमवस्थात्रयातीत, त्वं देहत्रयातीत, त्वं कालत्रयातीत, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकम्। त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तदमनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपं बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्रायत्री छन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनवेवं जतन्नारयं च तम्। वावेन पोतं च षष्ठयातं पतुपे पुरुषार्परं एवं धायति यो नित्यं स योगी योगिनां। गणपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तु जम्बूधाराय बलन्ताय विघ्ननाशिने शिवसुताय शिवरतमुक्तं नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुः व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय शान्ति गणेशाय। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादत्मासि नित्यं। ऋतं वच्चमिति सत्यं वच्चमि। अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय त्वं वाङ्मयचस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं त्वत्तो जायते सर्वजगदिदं त्वत्तस्तिष्ठति सर्वजगदिदं परिलयमेष्यति सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणयत्रयातीत त्वमवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकम्। त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवः सरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तदमनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपं बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्रायत्री छन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससम्। रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं। भक्तानुकम्पिनमेवं जतं दारं च तं। वावेन पोतं च सुष्टयातं पतुपे पुरुषार्परम्। एवं धायति यो नित्यं स योगी योगिनां गणम्। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तु जम्बूधाराये पलन्ताय पितुनलाशिने शिवसुताय शिवरतमुत्तं नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवांसहस्तनुः व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा, स्वस्ति न पूषा विश्ववेदा, स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय नमः। शान्ति गणेशाय नमः। ॐ नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादत्मासि नित्यम्। ऋतं वच्चमिति सत्यं वच्चमि। अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय, त्वं वाङ्मयचस्त्वं ब्रह्ममय, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि, सर्वजगदिदं त्वत्तो जायते, सर्वजगदिदं त्वत्तस्तिष्ठति, सर्वजगदिदं परिलयमेष्यति, सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणयत्रयातीत, त्वमवस्थात्रयातीत, त्वं देहत्रयातीत, त्वं कालत्रयातीत, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकम्। त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धम् एतत्तदमनुस्वरूपं मनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपं बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्राय त्रिछन्द गणपति देवता। ॐ गं गण। गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमेवं जतन्नारं च तम्। वावेन पोतं च षष्ठयातं पतुपे पुरुषात्परं एवं धायति यो नित्यं स योगी योगिनां गणं। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तुयं धाराये पलन्ताय पितङ्गलाशिने शिवसुताय शिवरतमुक्तं नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुः व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय शान्ति गणेशाय। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादत्मासि नित्यं। ऋतं वच्चमिति सत्यं वच्चमि। अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय त्वं वाङ्मयचस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं त्वत्तो जायते सर्वजगदिदं त्वत्तस्तिष्ठति सर्वजगदिदं परिलयमेष्यति सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणयत्रयातीत त्वमवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकम्। त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवः सरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम्। अनुस्वार परतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तद मनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्रायत्री छन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनवेवं जतन्दारं च तम्। वावेन पोतं च षष्टयातं पतुपे पुरुषार्परं एवं धायति यो नित्यं स योगी योगिनां गणं। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तुयं धाराये फलन्ताय विघ्ननाशिने शिवसुताय शिवरतमुत्तम नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुपु व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शां गणेशाय नमः। शान्ति गणेशाय नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादत्मासि नित्यं। ऋतं वच्चमिति सत्यं वच्चमि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मय च त्वं चिन्मय त्वं वाङ्मय च त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं त्वत्तो जायते सर्वजगदिदं त्वत्तस्तिष्ठति सर्वजगदिदं परिलयमेष्यति सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणयत्रयातीत त्वमवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूल। मूलाधारस्थितोऽसि नित्यं कं शक्तित्रयात्मकं। त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवः सरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तद मनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्रायत्री छन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनवेवं जतन्दारं च तम्। वावेन पोतं च षष्टयातं पतुपे पुरुषात्परं एवं धायति यो नित्यं स योगी योगिनां नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तुयं भूधाराये पलन्ताय विघ्ननाशिने शिवसुताय शिवरतमूर्तं नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुः व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय शान्ति गणेशाय। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादत्मासि नित्यं। ऋतं वच्चमिति सत्यं वच्चमि अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय त्वं वाङ्मयचस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं त्वत्तो जायते सर्वजगदिदं त्वत्तस्तिष्ठति सर्वजगदिदं। सर्वजगदिदं परिलयमेष्यति सर्वजगदिदं परिप्रत्येति। वं भूमिरापो नलो नीलो नभ त्वं चत्वारि वाक्पदानि त्वं गुणयत्रयातीत त्वमवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकम्। त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तदमनुस्वरूपं मनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्राय त्रिछन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमेवं जतन्दारं च तम्। वावेन पोतं च षष्ठयातं पतुपे पुरुषार्परं एवं धायति यो नित्यं स योगी योगिनां नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तुयं भूधाराये फलन्ताय विघ्ननाशिने शिवसुताय शिवरतमुत्तम नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुपु व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शां गणेशाय नमः। शान्ति गणेशाय नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादत्मासि नित्यम्। ऋतं वच्चमिति सत्यं वच्चमि। अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। चस्त्वं चिन्मय त्वं वाङ्मय चस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं त्वत्तो जायते सर्वजगदिदं त्वत्तस्तिष्ठति सर्वजगदिदं परिलयमेष्यति सर्वजगदिदं परिप्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणयत्रयातीत त्वमवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकम् त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तम् इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवः सरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तद मनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या गणकर्षि निच्छित्रायत्री छन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमेवं जतन्दारं च तम्। वावेन पोतं च षष्ठयातं पतुपे पुरुषार्परं एवं धायति यो नित्यं स योगी योगिनां गणं। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तु जम्बूधाराये पलन्ताय पितुनलाशिने शिवसुताय शिवरतमूर्तं नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुः व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय शान्ति गणेशाय। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादत्मासि नित्यं। ऋतं वच्चमिति सत्यं वच्चमि अवत्वं मा अववक्तारम्। अव। अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानम् वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मय चस्त्वं चिन्मय, त्वं वाङ्मय चस्त्वं ब्रह्ममय, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि, सर्वजगदिदं त्वत्तो जायते, सर्वजगदिदं त्वत्तस्तिष्ठति, सर्वजगदिदं परिलयमेष्यति, सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीत, त्वमवस्थात्रयातीत, त्वं देहत्रयातीत, त्वं कालत्रयातीत, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकम्। त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सर्वम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तदमनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्राय त्रिछन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमेवं जतन्नारं च तम्। वावेन पोतं च षष्ठयातं पतुपे पुरुषार्परं एवं धायति यो नित्यं स योगी योगिनां नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तु जम्बूधाराये पलन्ताय पितुङ्गलाशिने शिवसुताय शिवरतमुत्तम नमः। ॐ श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसहस्तनुपु व्यशेम देवहितं यदायु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति न सत्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति गणेशाय शान्ति गणेशाय। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादत्मासि नित्यम्। ऋतं वच्चमिति सत्यं वच्चमि। अवत्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानं वशिष्यम् अवपश्चातात् अवं पुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयचस्त्वं चिन्मय, त्वं वाङ्मयचस्त्वं ब्रह्ममय, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि, सर्वजगदिदं त्वत्तो जायते, सर्वजगदिदं त्वत्तस्तिष्ठति, सर्वजगदिदं परिलयमेष्यति, सर्वजगदिदं परिप्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणयत्रयातीत, त्वमवस्थात्रयातीत, त्वं देहत्रयातीत, त्वं कालत्रयातीत, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकम्। त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तम् इन्द्रस्तम् अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवः सरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतर अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तदमनुस्वरूपं मनुस्वरूपं गकारपूपरूपम् अकारो मध्यरूपम् अनुस्वारश्चानन्तरूपम् बिन्दुरुत्तररूपं नाद सन्धानं संहिता सन्धि सैषा गणेशविद्या। गणकर्षि निच्छित्रायत्री छन्द गणपति देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्त चतुर्हस्तं पारामङ्कुशधारिणं रदं च वरदं च हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तागं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनमेवं जतन्दारं च तम्। वावेन पोतं च षष्ठयातं पतुपे पुरुषार्परं लेवं धायति यो नित्यं स योगी योगिनां नमो व्रातपतये नमो गणपतये नमः प्रथमपतये। नमस्तेऽस्तु जम्बूधाराये पलन्ताय पितुनलाशिने शिवसुताय।